भगवद्गीते अध्याय हिनैद पुरुषोत्तमयोग वसुदेवसुतन्देवं कौसचानूरमर्तनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं ओम श्री परमात्मने नमः श्रीमद् भगवद् गीता अथ पंचदशो अध्यायः श्री, श्री भगवानुवाच ऊर्ध्वमूलमध शाखम् अश्वत्थम प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेदसवेदवित् अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न ना चादेर्न ना च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यम् पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्तास्सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदम व्ययंत न सूर्यो नशाको न, न यद्गत्वा ननिवर्तन्ते निवर्त त धाम परम मम ममैवांशो जीवलोक जीवभूत सनातन मनषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं रसनङ्घ्राणमेव च अधिष्ठाय मनश्चायौ विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतंतो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतंतो प्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयते खिलं यच्छन्द्रमसि यच्छाग्नौ तेजो विधि माश्य भूता धारायाम्य हम मोजसा उष्णा चौषधी सर्वास् सोमो भूवा रसत्मक अहं वैश्वा नरो भूवा प्राणीना श्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहम् हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यो वेदांत कृद्वेद विदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरस् चाक्षर एवच सर्वाणि भूतानि पूतस्थो अक्षर उच्यते उत्तम पुरुषत्वन्य परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य भिभर्तव्यय ईश्वरः यस, यस्मात् क्षरमतीतो हम अक्षरादपि चोत्तमः अतोस्मि लोके वेदेश प्रतितः पुरुषोत्तमः यो मामेव सम्मूढो यो मामेव सम्मूढो जानाति पुरुषोत्तमं स माम सर्वविद् माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रं इदमुक्तं मया नख एतद्बुद्ध्वा बुद्धिमान स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु